नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे चतुर्थः पाठः। जनवरी मासस्य 17 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। एतावता ग्रन्थस्य मङ्गलश्लोकाः तेषाम् अर्थश्च अधीतः। पञ्चश्लोकाः भूषणसारस्य ग्रन्थस्य आदौ विद्यन्ते। श्रीलक्ष्मीरमणं नौमि इति प्रथमश्लोके शिवाभिन्नं विष्णुं नमस्करोति कौण्डभट्टः। स्फोटरूपं तत्रैव तस्य स्फोटः इति शब्दब्रह्मणः वैयाकरणमते यः परमः सिद्धान्तः शब्दब्रह्म इति तस्य प्रतिपादनं करोति। अग्रेपि इष्टदेवता नमस्कारः ग्रन्थस्य प्रतिज्ञा। गौतम जैमिनीय वचन व्याख्यात्रिभिर्दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये इति कौण्डभट्टस्य प्रतिज्ञा। मीमांसाशास्त्रे न्यायशास्त्रे च ये ग्रन्थकर्तारः अथवा व्याख्यातारः तैः वैयाकरणानां सिद्धान्ताः दूषिताः। अतः अहं तान् सिद्धान्तान् साधकप्रमाणैः स्पष्टीकृत्य तेषां वचनानि दूषये अर्थात् तेषां वचनानि अयुक्तानि इति प्रतिपादयामि इति तस्य प्रतिज्ञा। एते सर्वेपि श्लोकाः भूषणसारस्य मङ्गलश्लोकाः। ततः भूषणसारः भट्टोजीदीक्षितानां वैयाकरणमतोन्मज्जनकारिकाणां व्याख्यारूपः। तत्र वैयाकरणमतोन्मज्जनकारिकासु प्रथमा कारिका अस्ति फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते। भाष्यमाधृत्य भट्टोजीदीक्षितेन शब्दकौस्तुभः इत्याख्यः वृत्तिग्रन्थः लिखितः। तत्र ये अर्थविषयकाः सिद्धान्ताः प्रतिपादिताः ते एव संक्षेपेण एतासु कारिकासु उच्यन्ते इति भट्टोजीदीक्षितानां कथनम्। ततः धात्वर्थप्रकरणम् आरब्धम्। तत्र धात्वर्थनिर्णये ग्रन्थस्य अध्ययनात् पूर्वं भूमिकारूपेण केचन अंशाः ज्ञातव्याः। वस्तुतः अस्मिन् ग्रन्थे दर्शनत्रयस्य वादाः विमृष्टाः सन्ति। धातोः अर्थस्य विषये तिङ् प्रत्ययानां च अर्थस्य विषये मीमांसकैः किमुच्यते, नैयायिकैः किमुच्यते, वैयाकरणैश्च किमुच्यते इति विमर्शः अस्मिन् ग्रन्थे अस्ति। अतः एतद् दर्शनत्रयरीत्या सिद्धान्तः कः इति आदौ ज्ञात्वा अनन्तरं कथं वादविवादः प्रचलति इति द्रष्टुं शक्नुमः। तत्र धात्वर्थनिर्णयविषये वैयाकरणानां सिद्धान्तः एषः। आदौ धात्वर्थः। धातोः कः अर्थः? सर्वेषां धातूनाम् अर्थद्वयं फलं व्यापारश्च। यथा पच् इति धातुः, पच धातोः विक्लित्तिः फलं तदनुकूलः व्यापारः। अधिश्रयणं, चुल्याः ज्वालनम्, उदकसेचनम् इत्यादि व्यापारः। एवं गच्छति गम् इति यत्र धातुः तत्र उत्तरदेशसंयोगः फलं तदनुकूलः पादचलनादिः व्यापारः। एवं सर्वेषां धातूनाम् अर्थद्वयं भवति, फलं व्यापारः। अर्थात् धातुः फलस्य वाचकः तथैव व्यापारस्यापि वाचकः। धातोः परं एतदेव उक्तं। पच धातोः विक्लित्तिः फलं तदनुकूलः व्यापारः। एवं गम धातोः उत्तरदेशसंयोगः फलं तदनुकूलः व्यापारः। तिङ् प्रत्ययः धातोः यः भवति तस्य चत्वारः अर्थाः सम्भवन्ति कर्तृकर्मसङ्ख्याकालाः। कर्तरि प्रयोगे कर्ता, कर्मणि प्रयोगे कर्म,
तथैव संख्या कर्तुः कर्मणो वा संख्या कालः भूतभविष्यद्वर्तमान इत्येतत् सर्वं तिङ् प्रत्ययेन ज्ञायते। किञ्च शाब्दबोधः शब्दैः अर्थस्य अवबोधनम् अथवा अवगमनं शाब्दबोधः इत्युच्यते। वैयाकरणानां मते व्यापारमुख्यविशेष्यकः शाब्दबोधः। इदानीम् अत्र षट् अर्थाः सन्ति। एकं तिङन्तं पचति इति यदा तिङन्तं स्वीक्रियते तत्र धातुभागेन फलं व्यापारः इति अर्थद्वयं, तिङ्भागेन कर्तृकर्मसंख्याकालाः इत्येवम् अर्थाः सर्वे बोध्यन्ते। एतेषु सर्वेषु अर्थेषु व्यापारः प्रधानं भवति। अन्येषां सर्वेषाम् अपि अर्थानां साक्षात् परम्परया वा व्यापारे अन्वयः भवति। फलं कर्ता कालश्च साक्षात् व्यापारे विशेषणम्। अर्थात् कालः यदि वर्तमानकालः तर्हि वर्तमानकालिकः व्यापारः, यदि चैत्रः कर्ता तर्हि चैत्राश्रयः व्यापारः, यदि विक्लित्तिः फलं तर्हि विक्लित्यनुकूलः व्यापारः इत्येवं फलं कर्ता कालः इत्येते त्रयः साक्षात् व्यापारे अन्वयं प्राप्नुवन्ति विशेषणत्वेन। संख्या कर्तरि अन्वेति अथवा कर्मणि प्रयोगे कर्मणि अन्वेति। पचति इत्यत्र एकवचनं, तत्र कर्तुः एकवचनम् इति गम्यते। एवं पचामः इति यदि प्रयोगः तर्हि प्रत्यये बहुवचनप्रत्ययः, अतः कर्तुः बहुवचनं तत्र गम्यते। कर्म फले अन्वेति। यथा तण्डुलान् पचति इति यदि प्रयोगः तर्हि तण्डुलानां विक्लित्तौ अन्वयः, यतोहि तण्डुलेषु एव विक्लित्तिः दृश्यते। फलाश्रयः कर्म। The definition of karma is that. What is karma? That which holds the phala. फलाश्रयः एव कर्म, अतः कर्मणः सर्वदा फले अन्वयः। अतः शाब्दबोधः कथं भवति? चैत्रः पचति इत्यस्ति। कथं शाब्दबोधः? किं प्रधानम्? कः अर्थः प्रधानम्? व्यापारः प्रधानम्। सः व्यापारः कीदृशः? फलस्य व्यापारे अन्वयः, अतः विक्लित्यनुकूलः व्यापारः। अनन्तरं कालस्य, आमां वदतु, वर्तमानकालिकः व्यापारः। चैत्राश्रयः व्यापारः, स च चैत्रः एकत्वसंख्यावच्छिन्नः, अतः एकत्वसंख्यावच्छिन्न चैत्राश्रयः वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः इति शाब्दबोधः। चैत्रः तण्डुलान् अपाक्षीत् इत्यस्ति। तत्र कथं? विक्लित्यनुकूलः व्यापारः, भूतकालिकः व्यापारः, बहुत्वावच्छिन्न तण्डुलाश्रय विक्लित्यनुकूलः व्यापारः, एकत्वसंख्यावच्छिन्न चैत्राश्रयः भूतकालिकः, बहुत्वसंख्यावच्छिन्न तण्डुलाश्रय विक्लित्यनुकूलः। तण्डुलाश्रयः व्यापारः न भवति, यतोहि व्यापारः तण्डुले नास्ति। तण्डुले तु विक्लित्तिरेव अस्ति, अतः बहुत्वसंख्यावच्छिन्न तण्डुलाश्रयाया विक्लित्तिः तदनुकूलः व्यापारः इति। एषः वैयाकरणमते शाब्दबोधः। अधुना मीमांसकानां दृष्ट्या कः सिद्धान्तः? मीमांसकाः किं वदन्ति इति पश्यामः। मीमांसकानां मते फलमात्रं धात्वर्थः। यथा पच इति धातुरस्ति चेत् विक्लित्तिः एव धात्वर्थः। गम इति यत्र धातुः तत्र उत्तरदेशसंयोगः एव धात्वर्थः। धातुः केवलं फलं बोधयति इति मीमांसकानां सिद्धान्तः। तेषां
मते व्यापारः अस्ति किल, व्यापारस्य भावना इति नाम। व्यापारः भावना उभयं समानं, किन्तु मीमांसकाः कुत्रापि व्यापारः इति न वदन्ति, सर्वत्र भावना इत्येव वदन्ति। आर्थी भावना शाब्दी भावना इति तेषां सिद्धान्तस्य मुख्यः अंशः। अतः भावना इत्युक्ते व्यापारः आख्यातस्य अर्थः। आख्यातः नाम तिङ् प्रत्ययः। फलं धातुना बोध्यते, तिङ् प्रत्ययेन तु भावना बोध्यते इति तेषां मतम्। फलव्यापारयोः सम्बन्धस्तु समानः। फलं व्यापारजन्यं। पाकस्य यः व्यापारः क्रियते, अधिश्रयणम् उदकसेचनम् इत्यादि, तेन विक्लित्तिः जायते। अतः फलं व्यापारेण जायते, व्यापारः फलस्य जनकः। जन्यजनकभावः सम्बन्धः समानः। अतः धात्वर्थस्य फलस्य आख्यातार्थे भावनायाम् अन्वयः। अस्माकं मते अपि फलस्य व्यापारे एव अन्वयः, किन्तु धात्वर्थफलस्य धात्वर्थे व्यापारे अन्वयः इति वैयाकरणसिद्धान्तः। धात्वर्थफलस्य तिङर्थे भावनायाम् अन्वयः इति मीमांसकानां सिद्धान्तः। अतः पचति इत्यस्य कः अर्थः? विक्लिक्त्यनुकूला भावना इत्येव अर्थः। वैयाकरणमते कः अर्थः? विक्लित्यनुकूलः एकत्वसंख्यावच्छिन्न कर्ताश्रयः व्यापारः। यतोहि कर्ता बोध्यते, तिङ् प्रत्ययेन कर्ता कालः। अत्रापि संख्या कालश्च अस्ति, किन्तु कर्तुः प्रतीतिः नास्ति, साक्षात् कर्तुः प्रतीतिः नास्ति। साक्षात् पदेन विक्लित्यनुकूला भावना इत्येव गम्यते। कर्ता तु अस्ति, कथं लभ्यते इति चेत् आक्षेपात् लक्षणया वा कर्तुः प्रतीतिः। आक्षेपः नाम यदि किमपि वस्तु विद्यते तर्हि तस्य कर्ता कश्चिदस्ति इति अनुमीयते। यत्र धूमः अस्ति तत्र अग्निः अस्ति इति वयं जानीमः। तथैव यत्र यः कोऽपि व्यापारः अथवा भावना अस्ति तत्र कर्तुः अस्तित्वं स्यादेव, कर्तारं विना भावना न सम्भवति इत्यतः आक्षेपात् कर्ता अस्ति इति वयं जानीमः। अथवा लक्षण, लक्षणा नाम शक्यसम्बन्धः लक्षण। साक्षात् शब्देन यः अर्थः प्रतीयते सः शक्यार्थः। यथा इदानीं गङ्गायां घोषः इत्यस्ति। गङ्गा शब्दः, शब्दात् कः अर्थः प्रतीयते? प्रवाहः, नदी इत्यर्थः एव गम्यते, सः शक्यार्थः। किन्तु शक्यार्थे घोषस्य सत्ता न शक्यते, न सम्भवति इत्यतः तत्सम्बन्धः तीरः, गङ्गातीरे घोषः इत्यर्थः अस्माभिः कल्प्यते, सा लक्षण। एवम् अत्रापि साक्षात् तिङ् प्रत्ययेन भावना एव उच्यते, किन्तु कर्तारं विना भावनायाः सम्भवः नास्ति इत्यतः भावनासम्बन्धे कर्तरि लक्षण। अतः काक्षेपात् अथवा लक्षणया कर्तुः प्रतीतिः भवति इति मीमांसकाः। वैयाकरणास्तु साक्षात् तिङ् प्रत्ययेन कर्ता बोध्यते इति, मीमांसकाः तिङ् प्रत्ययेन भावनैव बोध्यते, आक्षेपात् लक्षणया वा कर्तुः प्रतीतिः। कालः संख्या एतयोर्विषये कुत्रापि मतभेदः नास्ति, यतोहि सर्वेषां मते कालः प्रत्ययेनैव ज्ञायते, लकारः एव विहितः, अतः प्रत्ययेनैव ज्ञायते। संख्या अपि प्रत्ययेनैव ज्ञायते, अतः तत्र कस्यापि मतभेदः नास्ति। अन्येषु विषयेषु एव मतभेदः। भावना मुख्यविशेष्यकः शाब्दबोधः। यथा वैयाकरणाः व्यापारमुख्यविशेष्यकः शाब्दबोधः इति वदन्ति, तथैव मीमांसकमते भावना मुख्यविशेष्यकः शाब्दबोधः, तत्तु समानम्। संख्या कर्तरि विशेषणं यथा पूर्वं परस्परसम्बन्धः समानः, यथा वैयाकरणानां तथा मीमांसकानां। संख्या कर्तरि, कर्ता आक्षेपलभ्यः इति विशेषः, कर्ता आख्यातार्थे भावनायां विशेषणं, फलं कालश्च भावनायां विशेषणम्। अतः सम्बन्धः एवं दर्शयितुं शक्यः। तिङन्ते भागद्वयं, धातुः अस्ति,
तिङ् प्रत्ययः अथवा आख्यातः अस्ति तत्र धातोः एक एव अर्थः फलम् एव धातुना बोध्यते आख्यातप्रत्ययेन तु भावना संख्या कालः इति त्रयः अर्थाः साक्षात् उच्यन्ते वाचकाः कर्ता आक्षेपात् लक्षणया वा बोध्यते न तु केनचित् उच्यते एवम् अर्थेषु सत्सु एतेषु भावना प्रधानम् मीमांसकमते भावनायाः प्राधान्यम् फलं साक्षात् भावनायाम् अन्वेति फलानुकूला भावना विक्लित्यनुकूला भावना अथवा विक्लित्तिजनिका भावना कर्ता अपि भावनायाम् अन्वेति चैत्राश्रयिका भावना इत्यादि रीत्या कालः संख्या तु कर्तरि अन्वेति एकत्वसंख्यावच्छिन्न चैत्राश्रयिका भावना कालः साक्षात् भावनायाम् अन्वेति वर्तमानकालिका भावना इति एकं क्षणम् आगच्छामि एवं मीमांसकमते फलमात्रं धात्वर्थः भावना आख्यातस्य अर्थः भावना संख्या कालः इति एते त्रयः तिङ् प्रत्ययस्य अथवा आख्यातस्य अर्थाः तत्र भावना प्रधानम् आख्यातार्थस्य भावनायाः प्राधान्यं फलं कर्ता कालश्च साक्षात् भावनायाम् अन्वयं प्राप्नुवन्ति संख्या तु कर्तरि अन्वेति तर्हि कथं भवति शब्दबोधः मीमांसकानां मते चैत्रः पचति कः अर्थः किं प्रधानम् किं प्रधानं कः अर्थः प्रधानः भावना कीदृशी भावना विक्लित्यनुकूला अथवा विक्लित्तिजनिका भावना हा कः कालः वर्तमानकालिकी भावना
एकत्व संख्यावच्छिन्न चैत्राश्रयिका विक्लित्यनुकूला वर्तमानकालिकी भावना एकत्व संख्यावच्छिन्न चैत्राश्रयिका विक्लित्यनुकूला अथवा विक्लित्यजनिका समान अर्थः वर्तमानकालिकी भावना इत्येवं वस्तुतः शाब्दबोधे अन्ते यः शाब्दबोधः तस्य वैयाकरणमते मीमांसकमते च भेदः नास्ति तत्रापि किमुच्यते एकत्वसंख्यावच्छिन्न चैत्राश्रयः विक्लित्यनुकूलः वर्तमानकालिकः व्यापारः इत्युच्यते व्यापारस्य स्थाने यदि भावना इति वदामः तर्हि शाब्दबोधः समानः किन्तु कस्मात् प्रतीयते सः अर्थः इत्यत्र भेदः अस्मन्मते व्यापारः धात्वर्थः कर्ता तिङर्थः एतेषां मते भावना तिङर्थः फलमात्रं धात्वर्थः कर्ता आक्षेपलभ्यः लक्षणया वा ज्ञायते अयं मीमांसकानां सिद्धान्तः अग्रे नैयायिकानां सिद्धान्तः किञ्चित् ज्ञायते कस्यचित् सन्देहः अस्ति चेत् so for people who are here for the first time for this class, maybe I don't know if you had the time to go through the earlier classes. We did 3 classes before this. So Bhushanasara is a advanced text of grammar. Okay, it's a very different text of grammar in that it does not talk about what we normally know as grammar. Say what is the sutra or what is the prakriya, what is the how do we derive a word. So it is not at all discussed here, very minimally. Okay, I mean even the mention of sutras is quite minimal. So when you go through the first few classes, you will know that there are two kinds of texts in Vyakarana. So the normal text that we have studied so far, whether it is the Ashtadhyayi or Kashika, Siddhanta Kaumudi, Laghu Kaumudi, all those focus on the derivation of words. So what are the different kinds of words, what are the Prakriti, Pratyaya, and so on. Okay, but there is another series of texts, of course with the Mahabhashya, but mainly starting with the Vakyapadiya. So these are called the Darshanika texts or the Arthika texts, which focus on the meaning part of it. That is, what is a word? How is meaning derived from a word? What is the relation between word and its meaning? How do we understand whenever there is a sentence? How do we understand it? What is the understanding we derive from it? What is the process through which we understand it? So these are all the issues which are discussed in the Darshanika texts or the semantic texts. These are discussed not only in grammar but also in Mimamsa and Nyaya Shastra. Okay, so Vaiyakarana Bhushanasara is one of the principal texts of this kind which are studied today in grammar. Okay, so it was composed by Kaunda Bhatta, who was the son of the brother of Bhattoji Dikshita. It is one of the major texts in this type today. So in this he takes up all the different siddhantas and finally establishes what is the Vyakarana Siddhanta. Okay. So we have not yet started with the text proper of Bhushanasara. We are just doing some introductory stuff to understand what is it that the different darshanas maintain with regarding to dhatu. Since the prakarana that we are studying is called the Dhatvartha Prakarana, it discusses mainly the meaning of a dhatu and the thing. So the tinganta. So dhatu and thing, and how do we derive meaning from it. So we are now discussing what is the siddhanta of the different schools of thought regarding this. So we did the Vyakarana Siddhanta and we did the Mimamsakas. So we are also going to deal with the Nayayika Siddhanta. So those of you who have missed the earlier classes, you can just go through them. They are all available in the portal already. So then you'll have a better idea of what I am talking about right now, maybe. So there are also in the first
ग्रन्थाध्ययने उपयोगिनी सामग्री, you will find 3 files. One is the just the karikas of the text, okay, to the original text called the Matonmajjana. So these we will be reading every day as a Parayanam. So these are the things which are to be known for this Prakarana. So the second one gives only the Moola of Bhushanasara, the original text only. The third file, it gives details of the published editions of Bhushanasara in case you are interested in having a copy. There are also several links to texts which are available online, okay, for Bhushanasara, I mean with special Vyakhyanas. So these are all old publications which are currently out of print, but these are available for free download from mainly from archive.org and other places. So you can use any of these to download the text of Bhushanasara. Okay. इदानीम् अग्रे गच्छामः. वैयाकरणानां मीमांसकानां च सिद्धान्तः ज्ञातः. वैयाकरणमते फलं व्यापारश्च धात्वर्थः, कर्तृकर्मसङ्ख्याकालाः तिङर्थाः, व्यापारमुख्यविशेष्यकः शाब्दबोधः. मीमांसकानां मते फलमात्रं धात्वर्थः, भावना आख्यातार्थः, भावनासङ्ख्याकालश्च आख्यातार्थः, कर्ता आक्षेपात् लक्षणया वा लभ्यते, भावनामुख्यविशेष्यकः शाब्दबोधः. नैयायिकानां मतमिदानीं पश्यामः. नैयायिकानां मते फलं व्यापारश्च धात्वर्थः, यथा वैयाकरणानां तथा नैयायिकानाम् अपि फलं व्यापारः इति उभयं धात्वर्थः इति नव्यनैयायिकाः. वस्तुतः प्राचीननैयायिकास्तु व्यापारमात्रं धात्वर्थः, फलं द्वितीया विभक्त्यर्थः इति वदन्ति. नैयायिकानां मध्येपि प्राचीनाः नवीनाः इति गणद्वयम् अस्ति. तत्र प्राचीननैयायिकानाम् एतन्मतं, किन्तु नव्यनैयायिकानां मते फलं व्यापारश्च धात्वर्थः इति. आख्यातार्थः कृतिः. So they have an additional component called kriti. कृतिः व्यापारः इत्यनयोः भेदः तैः प्रदर्श्यते. चेतनानिष्ठः अर्थात् आत्मनिष्ठः व्यापारः कृतिः अथवा कर्तृत्वं. शरीरनिष्ठः व्यापारः इत्येव भेदः. That which we see physical movement or action in the body is called vyapara, whereas in the body or any living body, शरीरनिष्ठः व्यापारः, चेतनानिष्ठः अर्थात् आत्मनिष्ठः कृतिः. So kriti is that which resides in the atman. It is not what you see physical movement, but without which, without the atman, you will not see vyapara. So kriti is something which is even internal or more sukshma than vyapara. अतः आख्यातार्थः कृतिः. व्यापारः धातुना लभ्यते, किन्तु कृतिः यतोहि कर्तरि विद्यते. कृतिः, सा कृतिः अथवा कर्तृत्वरूपः अर्थः तिङ् प्रत्ययेन लभ्यते इति तेषां मतं. कृतिः वैयाकरणमते वा मीमांसकमते वा पृथक् न स्वीक्रियते. अस्मन्मते तु सर्वोऽपि व्यापारः, चेतनानिष्ठः शरीरनिष्ठः सर्वोऽपि व्यापारः इत्येव उच्यते, सर्वोऽपि धातुलभ्यः इत्येव. किन्तु तेषां मते व्यापारः कृतिः इति भिन्नतया प्रतिपाद्यते. अतः कृतिः संख्याकालश्च आख्यातस्य तिङः अर्थः इति तेषां मतम्. कर्ता कुत्र अस्ति? कर्ता तु तिङन्तेन नैव लभ्यते इति नैयायिकानां मतं. कर्ता तु प्रथमान्तपदादेव लभ्यते इति ते वदन्ति. यथा रामः पठति इत्यस्ति, तर्हि पठति इत्यनेन कर्ता न ज्ञायते, केवलं कर्तृत्वम् अथवा कृतिरेव ज्ञायते. कर्ता तु रामः इति प्रथमान्तपदादेव ज्ञायते इति तेषां मतम्.
फलं व्यापारे अन्वेति अनुकूलत्वसम्बन्धः तत्र मतभेदः नास्ति धात्वर्थफलं धात्वर्थे व्यापारे विशेषणत्वेन अन्वेति व्यापारः कृतौ अन्वेति कृतिः अस्ति इत्यतः अत्र व्यापारः मुख्यः न व्यापारः कृतौ अन्वेति मीमांसकमते वैयाकरणमते च व्यापारस्यैव प्राधान्यं नैयायिकमते व्यापारस्य प्राधान्यं नास्ति द्वयमपि अस्ति व्यापारः अपि अस्ति कृतिः अपि अस्ति व्यापारः कृतौ विशेषणं कृतिः कर्तरि विशेषणं तत्र कर्तुः एव प्राधान्यं न तु व्यापारस्य व्यापारः कालश्च कृतेः विशेषणं संख्या कर्तुः विशेषणं संख्या तु सर्वदा कर्तुरेव विशेषणं भवति आख्यातार्थकृतिः आश्रयत्वसम्बन्धेन कर्तरि अन्वेति कर्ता प्रथमान्तपदेन ज्ञायते अतः कृतेः कर्तरि अन्वयः कर्ता प्रधानम् एतत् स्मर्तव्यं वैयाकरणमते कर्ता व्यापारे अन्वेति अर्थात् कर्ता विशेषणं व्यापारः विशेष्यम् अत्र तु कृतिः अथवा व्यापारः विशेषणं कर्ता विशेष्यं कर्तुः एव प्राधान्यं प्रथमान्तमुख्यविशेष्यकः शाब्दबोधः नैयायिकमते अत्र धातुः अस्ति तिङ् अथवा आख्यातः अस्ति तथैव प्रथमान्तपदमपि अस्ति प्रथमान्तपदं विना शाब्दबोधः न सम्भवति नैयायिकमते अस्माकं मते तु केवलं पचति इत्युक्ते तत्रैव सर्वमपि अस्ति किन्तु तेषां मते तथा न भवति अतः धातुः आख्यातः प्रथमान्तपदं सर्वमपि अपेक्षितं फलं व्यापारश्च धातोः अर्थः कृतिः संख्या कालश्च तिङ् प्रत्ययस्य अर्थः कर्ता प्रथमान्तपदात् लभ्यते इत्येवम् अत्र कृतिः इति विशिष्टं मीमांसकमते वा वैयाकरणमते वा नास्ति कृतिः व्यापारभिन्ना कृतिः नास्ति कृतिः इति यदुच्यते तत्तु व्यापारे एव अन्तर्भाव्यते वैयाकरणैः नैयायिकैश्च मीमांसकैश्च किन्तु नैयायिकमते व्यापारः भिन्नः कृतिः भिन्ना कृतिः इत्यनेन चेतनानिष्ठः व्यापारः अथवा कर्तृत्वम् उच्यते इदानीम् एतेषां कथं परस्परसम्बन्धः एतेषु अर्थेषु उपस्थितेषु कर्ता प्रधानम् अर्थात् प्रथमान्तपदस्य यः अर्थः कर्तरि प्रयोगे कर्ता कर्मणि प्रयोगे कर्म तदेव प्रधानम् फलं व्यापारे अन्वेति व्यापारः कृतौ अन्वेति कालः अपि कृतौ अन्वेति कृतिः कर्तरि अन्वेति इत्येवं सम्बन्धः संख्या अपि कर्तरि अन्वेति फलं व्यापारे व्यापारः कृतौ कालः कृतौ कृतिः कर्तरि so the final point is कर्ता संख्या अपि कर्तरि अन्वेति इति नैयायिकसिद्धान्ते शाब्दबोधः तर्हि कथं चैत्रः पचति कथमर्थः बुध्यते चैत्रः इति प्रधानं चैत्र is the principal because he is the कर्ता चैत्रः कर्ता हा कीदृशः चैत्रः एकत्वसङ्ख्यावच्छिन्नः चैत्रः संख्या कर्तरि अन्वेति पुनश्च कीदृशः चैत्रः what are the things you have with the कर्ता संख्या अन्वेति अतः एकत्वसङ्ख्यावच्छिन्नः चैत्रः कृतिमान् कृतिमान् चैत्रः कीदृशी कृतिः व्यापारानुकूलकृतिमान् कश्चित् व्यापारः अस्ति फलमेव विक्लित्तिः विक्लित्तिः सर्वदा फलमेव विक्लित्यनुकूलः व्यापारः व्यापारानुकूला कृतिः अतः विक्लित्यनुकूल व्यापारानुकूल कृतिमान् चैत्रः एकत्वसङ्ख्यावच्छिन्नः चैत्रः कीदृशी कृतिः वर्तमानकालिकी कृतिः अतः विक्लित्तिः फलं विक्लित्यनुकूलः व्यापारः विक्लित्यनुकूल व्यापारानुकूला कृतिः वर्तमानकालिकी कृतिः तत् कृतिमान् चैत्रः
अतः विक्लित्यनुकूल व्यापारानुकूल वर्तमानकालिक कृतिमान् एकत्वसंख्यावच्छिन्नः चैत्रः। चैत्रः कर्ता प्रधानः, कर्तरि संख्या साक्षादन्वेति, अतः एकत्वसंख्यावच्छिन्नः चैत्रः। कृतिः अपि साक्षात् कर्तरि अन्वेति, अतः कृतिमान् चैत्रः। कृतौ तु द्वयमस्ति, वर्तमानकालिक कृति व्यापारानुकूल कृतिः, अतः व्यापारानुकूल वर्तमानकालिक कृतिः। स च व्यापारः कीदृशः? विक्लित्यनुकूल व्यापारः। विक्लित्यनुकूलः यः व्यापारः तदनुकूल वर्तमानकालिक कृतिः तद्वान् चैत्रः इति शब्दबोधः नैयायिकमते। मतत्रयस्य तुलनां पश्यामः। अत्र कश्चित् प्रश्नः अस्ति, कृतिः नाम कः इति। नैयायिकमते अस्ति कृतिः व्यापारः। सामान्येन यदा व्यापारः इति वयं वदामः तदा एक्शन् इति यदुच्यते स एव व्यापारः इति वैयाकरणानां मते तथा मीमांसकानां मते। किन्तु नैयायिकानां मते एषः व्यापारः अथवा एक्शन् इत्येतत् द्विविधं भवति। एकं तु बाह्य शरीरे यत् स्पन्दादिकं दृश्यते, so the physical movements that you see in the body, शरीरनिष्ठः, सः व्यापारशब्देन अभिधीयते नैयायिकैः। आत्मनिष्ठः कश्चित् काचित् क्रिया, but for any physical movement you require some action in the self or in the atman, अतः आत्मनिष्ठः, आत्मनिष्ठा या क्रिया सा कृति शब्देन व्यवह्रियते. So the distinction between kriti and vyapara is seen only according to the Naiyayikas and not according to Vyakarana or Mimamsa. So in all other cases any kind of action is denoted by the term vyapara, which is synonymous to bhavana or kriti or kriya. Everything is the same according to the other schools, but in Naiyayikas they maintain a distinction between शरीरनिष्ठः व्यापारः and चेतनानिष्ठः अथवा आत्मनिष्ठा कृतिः। ओके, इदानीं मतत्रयमपि युगपत् पश्यामः चेत् व्याकरणसिद्धान्तः कः? फलं व्यापारश्च धात्वर्थः, कर्ता कर्म संख्या कालः आख्यातार्थः अथवा तिङर्थः। फलं कालश्च व्यापारे विशेषणं, संख्या कर्तरि विशेषणं, कर्ता व्यापारे विशेषणम्। अतः फलं कालः कर्ता इत्येतत् त्रयमपि साक्षात् व्यापारे अन्वेति। विक्लित्यनुकूलः व्यापारः, वर्तमानकालिकः व्यापारः, कर्त्राश्रयः व्यापारः। संख्या तु कर्तरि, एकत्वसंख्यावच्छिन्नः कर्ता चैत्रः कश्चित् इत्येवं परस्परसम्बन्धः। व्यापारमुख्यविशेष्यकः शाब्दबोधः। शाब्दबोधे अन्ते किं बुध्यते? व्यापारः एव बुध्यते इति अस्माकं मतम्। मीमांसकानां मते तु फलमात्रं धात्वर्थः, भावना संख्या कालश्च आख्यातार्थः। वैयाकरणैः व्यापारपदेन यदुच्यते तदेव भावना इत्यनेन मीमांसकैः उच्यते। भावना तिङ् प्रत्ययस्य अर्थः, तया सह संख्याकालश्च आख्यातार्थः। कर्ता तु आक्षेपात् लक्षणया वा लभ्यते। फलं कालश्च भावनायां विशेषणं, संख्या कर्तरि, कर्ता पुनः भावनायाम्। अत्र परस्परसम्बन्धे भेदः नास्त्येव, समानः। भावना मुख्यविशेष्यकः शाब्दबोधः। अतः फलं विक्लित्यनुकूला भावना, वर्तमानकालिकी भावना, कर्त्राश्रया भावना, स च कर्ता एकत्वसंख्यावच्छिन्नः इत्येवं परस्परसम्बन्धः। नैयायिकानां मते तु फलं व्यापारश्च धात्वर्थः, कृतिः संख्या कालश्च आख्यातार्थः, कर्ता प्रथमान्तपदस्य अर्थः। फलं कालश्च व्यापारे अथवा कृतौ विशेषणं, वस्तुतः कृतौ, कालः कृतौ विशेषणं, संख्या कर्तरि विशेषणं, व्यापारः कृतौ विशेषणं, कृतिः
कर्तरि विशेषणम् अतः कर्तृमुख्यविशेषकः अथवा प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः नैयायिकानां मते इत्येवं व्याकरणस्य मीमांसायाः न्यायश्च सिद्धान्तः भूषणसारे कौण्डभट्टेन मीमांसकानां मतं तथा नैयायिकानां मतं विमृश्य तत्र बाधकप्रमाणानि प्रदर्श्य वैयाकरणानां सिद्धान्तः प्रतिपाद्यते so what he will finally tell is this katham ityetat agre granthena ज्ञातव्यम् any questions इदानीं वस्तुतः ग्रन्थं प्रविशामः प्रतिज्ञातमाह फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् मूलकारिका अर्थात् भट्टोजिदीक्षितैः वैयाकरणमतोन्मज्जनग्रन्थे द्वितीया एषा कारिका अस्य व्याख्यानं कौण्डभट्टः भूषणसारे करिष्यति A major part of Dhatvartha Prakarana involves a Vyakhyan of this Karika. So a single Karika takes up a majority of this Prakarana. Asya arthaha eva punaha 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 bahubhihi रीतिभिः उच्यते अतः बहुमुख्या कारिका परीक्षा दृष्ट्या अवगमन दृष्ट्या च बहुमुख्या इयं कारिका प्रतिज्ञातम् आह किं प्रतिज्ञातम् तत्र निर्णीत एवार्थः फणिभाषितभाष्याब्धेः शब्दकौस्तुभौ धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते इति प्रतिज्ञातं भट्टोजिदीक्षितैः शब्दकौस्तुभे प्रकृतीनां प्रत्ययानां ये अर्थाः निर्णीताः ते अर्थाः अत्र संक्षेपेण कथ्यन्ते तत्र व्यापारस्य अथवा क्रियायाः प्राधान्यात् आदौ तदर्थः उच्यते फलव्यापारयोः धातुः आश्रये फलव्यापारयोः धातुः आश्रये तु तिङः स्मृताः फले प्रधानं व्यापारः तिङर्थः तु विशेषणम् इत्यनेन एतावदुक्ताः सर्वे सिद्धान्ताः तेन उक्ताः कः अर्थः धात्वर्थः धातुः फलव्यापारयोः वाचकः इत्यर्थः अर्थात् धातुना फलम् उच्यते व्यापारश्च उच्यते आश्रये तु तिङस्मृताः तिङ प्रत्ययाः आश्रये कस्य आश्रये फलव्यापारयोः आश्रये फलाश्रयः नाम कर्म सो सर्वदा फलं यद्भवति तस्य आश्रयः कर्म यथा विक्लित्तिः पच धातोः फलं कुत्र दृश्यते विक्लित्तिः तण्डुलेषु दृश्यते अतः तण्डुलाः कर्म कर्म नाम किं फलाश्रयः एव कर्म सर्वेषु धातुषु समानम् that which holds or in which we see the phala is karma sarvatra tadeva व्यापाराश्रयः व्यापारः कुत्र दृश्यते पच धातौ व्यापारः अस्ति अधिश्रयणं चुल्याः ज्वालनम् उदकसेचनम् एतत् सर्वं कः करोति पाचकः करोति कर्ता अतः व्यापाराश्रयः कर्ता आश्रये तु तिङस्मृताः अतः फलाश्रयः कर्ता कर्म व्यापाराश्रयः कर्ता एतत्तु तिङ प्रत्ययेन ज्ञायते तेन सह संख्याकालश्च अस्ति किन्तु नोच्यते यतोहि तत् विवादास्पदं न सर्वेषां मते संख्याकालश्च तिङर्थः एव अतः विशिष्य नोच्यते किन्तु सोऽपि तिङर्थः फले प्रधानं व्यापारः यत्र फलं व्यापारः इत्युभयमपि धातुना बोध्यते तत्रापि फलस्य अपेक्षया प्रधानं व्यापारः व्यापारस्यैव प्राधान्यं भवति तिङर्थः तु तिङः ये अर्थाः कर्म कर्ता इत्यादयः ते सर्वेपि विशेषणान्येव कर्ता व्यापारे विशेषणं कर्म फले विशेषणं संख्या कर्तरि विशेषणं कालः व्यापारे विशेषणम् इति तिङर्थाः सर्वेपि विशेषणीभूताः फलव्यापारयोर्मध्ये अपि व्यापारस्यैव प्राधान्यं फलं तु विशेषणम्
अत एव व्यापारमुख्यविशेष्यकः शाब्दबोधः वैयाकरणसिद्धान्तः इति कारिकायाः स्थूलः अर्थः। धातुरिति इतः परं भूषणसारस्य पङ्क्तयः. So this original karika is from the Matounmajjana of Bhattoji Dikshita. So next Kaundabhatta starts explaining this karika. Kaundabhattaः एतां कारिकां व्याख्याति. धातुरिति फलव्यापारयोः धातुः किम्? फलव्यापारयोः धातुः किम्? स्मृतः इति वचनविपरिणामेन अन्वयः. आश्रये तु तिङस्मृताः इत्यत्र बहुवचनमस्ति. अत्र तु धातुः फलव्यापारयोः स्मृतः इति वचनविपरिणामेन अन्वयः. फलव्यापारयोः धातुः स्मृतः, आश्रये तु तिङस्मृताः इति श्लोकस्य अन्वयः. स्मृताः इत्येव उक्तम्, अत्रापि स्मृतः इत्यस्य अन्वयः एकवचने, धातुः इत्येकवचने, अतः एकवचने अस्ति. विपरिणामः कर्तव्यः. फलव्यापारयोः धातुः स्मृतः, आश्रये तु तिङस्मृताः इति कारिकायाः अन्वयः. स्मृतः इत्यस्य कः अर्थः? वाचकत्वेन स्मृतः, अर्थात् फलस्य व्यापारस्य च वाचकः धातुः. सो धातुना फलम् उच्यते, व्यापारश्च उच्यते. धातुः फलस्य व्यापारस्य च वाचकः. तिङः आश्रयाणां वाचकाः. आश्रयः नाम फलाश्रयस्य व्यापाराश्रयस्य च वाचकाः तिङ् प्रत्ययाः इति अर्थः. फलं विक्लित्यादि. फलं नाम किम् इत्यस्ति. विक्लित्यादि इति दत्तं. यतोहि सामान्यतः फलं किम्? इदानीं पाकस्य किं फलं? भोजनम् अथवा बुभुक्षा निवृत्तिः. वस्तुतः किं निमित्तं वयं पचामः? भोजनार्थम् अथवा बुभुक्षा निवृत्त्यर्थम्. अतः लोके सामान्यतः फलम्, इदानीं ज्योतिष्ठोम यज्ञं करोति, किं फलं? स्वर्गप्राप्तिः फलम् इत्येव उच्यते किल. सामान्यतः इदानीं शालां गच्छति, किं फलम्? अध्ययनं फलम् इत्यादिरीत्या लोके फलम् इत्यनेन प्रयोजनम् उच्यते, तस्य कार्यस्य प्रयोजनं. यस्यार्थस्य प्रसिद्ध्यर्थम् आरभ्यन्ते पचादयः तत् प्रधानं फलं तेषां. यस्य अर्थस्य नाम प्रयोजनस्य साधनार्थं पचादयः नाम पचति इत्यादि धातवः आरभ्यन्ते, तदेव प्रधानं फलम् इति भर्तृहरिः वाक्यपदीये वदति. यथा पचति इत्यस्य फलं भोजनम् अथवा क्षुन्निवृत्तिः, बुभुक्षानिवृत्तिः एव वस्तुतः प्रयोजनं. खादति तत्तु साक्षात् बुभुक्षानिवृत्तिरेव फलं. यजति इत्यस्य स्वर्गप्राप्तिः फलम् इत्यादि लोके व्यवहारः अस्ति, किन्तु तत् फलं धातुना नोच्यते. यतोहि इदानीं पचति इत्यस्ति, यः कोऽपि खादतु न खादतु, पचति इति धातोः अर्थस्तु भवत्येव. पचति इति धातुः यदा प्रयुज्यते तत्र नियमेन भोजनं भवत्येव इति नास्ति. यदि पाकः भोजनार्हः नास्ति तर्हि भोजनं न भवेत्. अतः यद्यपि एतत् प्रयोजनम् इत्युच्यते, नियमेन तस्य धातोः प्रयोगे एतत् सिद्ध्यति इति नास्त्येव. यज्ञं करोति, स्वर्गापेक्षया करोति, स्वर्गं प्राप्नोति वा न वा वक्तुं न शक्यते. एवं खादति, तेन बुभुक्षानिवृत्तिः भवति वा? न भवेत्. यदि पर्याप्तं नास्ति तर्हि बुभुक्षानिवृत्तिः न भवेत्. अतः यद्यपि एतत् लोके फलशब्देन एतादृशाः अर्थाः स्वीक्रियन्ते, तथापि अत्र फलशब्देन तत् न विवक्षितम्. अत एव फलं विक्लित्यादि इत्युच्यते. एतादृशं फलम् अस्मिन् श्लोके फलव्यापारयोः धातुः इत्यत्र न विवक्षितम्. यतोहि पच् इति धातुना न केनापि भोजनं गम्यते. When we say pachati, even though the purpose may be that you will never think of bhojana, you're only thinking of cooking. And what is the resultant of that cooking is the object being cooked, vikliti. So whenever you have pachati, you will definitely have vikliti. If the action of pachati happens, you will definitely get the phala of vikliti, whether it results in bhojana or not. Similarly, yatra gacchati ityasti. तत्र उत्तरदेशसंयोगः भवत्येव, तदेव फलं. शालां गच्छति,
तेन ज्ञानं प्राप्यते अध्ययनं भवति न वा इत्येतत् असम्बद्धम् उत्तरदेशसंयोगस्तु भवत्येव अतः यत्तु नियमेन तेन धातुना उच्यते तदेव फलम् अत एव वाचकः इत्युक्तम् साक्षात् तस्मिन् धातौ प्रयुक्ते यस्य नियमेन प्रतीतिः भवति तदेव तस्य फलम् न हि एतादृशं फलं धात्वर्थः भोजननिवृत्तिः ऐ मीन् बुभुक्षानिवृत्तिः भोजनं स्वर्गः इत्यादिकं धात्वर्थः न तर्हि किम् इति चेत् पारिभाषिकं फलं व्याकरणशास्त्रे फलं नाम किम् तद्धात्वर्थविशेषणत्वे सति तद्धात्वर्थत्वम् तद्धात्वर्थत्वं धात्वर्थं धातुना वाच्य यदुच्यते तदेव फलं धातुवाच्यत्वं फलस्य लक्षणं किन्तु धातुवाच्यं द्वयमस्ति फलमस्ति व्यापारः अपि अस्ति अतः तद्धात्वर्थविशेषणत्वे सति यत्र फलं व्यापारः इति उभयमस्ति तत्र फलं व्यापारस्य विशेषणम् अतः धात्वर्थस्य व्यापारस्य विशेषणत्वे सति तद्धात्वर्थत्वं धातुवाच्यत्वं तदेव फलत्वम् कर्मकृत् प्रत्यय असमभिव्याहारे इत्यस्ति तदग्रे पश्यामः यतोहि यत्र कर्मार्थककृत् प्रत्ययाः सन्ति तदा एतल्लक्षणं न युज्यते सामान्यतः तद्धात्वर्थविशेषणत्वे सति तद्धात्वर्थत्वं फलत्वं meaning what does it mean it means that such a phala is compulsorily conveyed by the dhatu okay and it is an adjective to something else which is also conveyed by the dhatu so both these things are required so whenever we are saying pachati so there are two things which are compulsorily conveyed one is the resultant something being cooked and the other is the action of cooking so now when we talk of viklitti or the state of being cooked it is a dhatvartha because wherever we use pach dhatu that meaning is there the meaning of being cooked is always there without it we cannot use pachati okay so tadhatvarthatvam punah tadhatvartha visheshanatvam it is also visheshana to the other meaning conveyed by the dhatu which is the vyapara so viklityanukulaha vyaparaha so the dhatu does not convey phala as the predominant artha so pachi iti dhatuh yatra prayujyate tatra vyaparah eva pradhanam the action which results in viklitti atah स एव अर्थः बोध्यते अतः विक्लित्तिः तद्धात्वर्थत्वे सति तद्धात्वर्थविशेषणत्वमपि अस्ति अतः विक्लित्तिः एव फलम् so there are different phrases I mean different ways in which it is phrased instead of visheshanatva we can have janyatva तद्धात्वर्थ जन्यत्वे सति तद्धात्वर्थत्वम् अर्थात् अधिश्रयणादि व्यापारजन्यत्वे सति पचधात्वर्थत्वम् अस्ति अतः विक्लित्तिः अथवा तद्धात्वर्थ प्रयोज्यत्व there are minute differences between janya prayojya and visheshana we will leave that to the commentators for now so this is what is the phala अत्र अस्यां कारिकायां फलम् इत्यनेन विक्लित्यादि पारिभाषिकं फलम् उद्दिश्यते तच्च पारिभाषिकं फलं कीदृशं तद्धात्वर्थविशेषणत्वे सति तद्धात्वर्थत्वं फलत्वं तादृशमेव फलं धातुना उच्यते एवं फलव्यापारयोः धातुः वाचकः फलं विक्लित्यादि अत्र उदाहरणं विक्लित्तिः it is given as the common thing because it's easy to see viklitti rather than other dhatus okay व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया फलम् इत्यस्य फलव्यापारयोः धातुः इत्युक्तं तत्र फलं नाम किम् इत्युक्तं व्यापारः नाम कः इति अग्रे वक्ष्यति अग्रिमकक्ष्यायां पश्यामः प्रश्नाः सन्ति any questions Vasu ji नमस्ते जी वदतु धात्वर्थ सम्बन्धे भू धातु अस्ति
वदतु। अत एव वैयाकरणैः भूधातुः न स्वीक्रियते, पचधातुमेव वयम् आश्रयामः। भू, भवति, जानाति इत्यादयः क्लिष्टाः धातवः। सत्यं, प्रश्ने दोषः नास्ति, बट वी नेवर टेक, इफ यू टेक एनी व्याकरण टेक्स्ट दे विल नॉट टेक भू और ज्ञा एज द फर्स्ट बिकॉज इट इज अ कॉम्प्लिकेटेड धातु। भूधातोः कः अर्थः इति यदि प्रश्नः, सत्तानुकूलः व्यापारः. So satta or existence is the phala, and anything which is required for that existence is called the vyapara. So it is there. I mean, both the phala vyapara distinction is still there in bhavati, but it is not as easily perceptible as it is in pachati. That is the reason we take pachati. That's I know very little about any of these. no, it's okay. But my mind goes because in philosophy, Hmm. that's how we have to start with this most difficult dhatu. Atato Brahma Jignasa. Yes. No. Dhatum Ichcha Jignasa. So Jna dhatu. Yeah, So Jnanarthaka dhatus and Sattarthaka dhatus, Iccharthaka dhatus, they are all extremely complicated for all philosophies. See, as I said, such discussions, the discussion regarding the meaning of dhatus or these things, they are not only the purview of Vyakarana. Okay, so they are carried out in all Shastras, and all Shastras struggle with dhatus which are such, mainly Jnana, Ichcha and Satta. So those kind of dhatus are always problematic. So the karta is very elusive there. That's the problem. Yes, it is. But I'm sorry, I didn't mean to, because that's, see, all these things, no, it is a ultimately. very valid question, because I mean, finally we have to go there to understand what is bhavati or janati. It is just, see, even there they do. तत्र कर्ता कथं व्यापाराश्रयत्वात् कर्तृत्वमपि अस्ति, कर्माश्रयत्वात् कर्म फलाश्रयत्वात् कर्मत्वमपि अस्ति. So that is why the dhatu is akarmaka, because both the phala and vyapara are in the same adhikarana. So when I say vrikshaha bhavati, the phala is satta, existence, and the vyapara which is required to make sure it exists and does not wither away or die. So that vyapara, both things are present in the same adhikarana. That is why we call it as akarmaka. That is how we define the difference between sakarmakas and akarmakas. So where this thing is not clear, the difference between phala and vyapara is not clear, so there will be some difficulties. So we will see them later in these texts. Thank you. Thank you very much. No problem. अन्यः प्रश्नः अस्ति. The Vedantins generally accept the Mimamsakas. In this case also, do they accept the Mimamsakas in understanding the dhatus and akhyatas? Vedante sakshat asya vicharah nasti. I mean, the Vedanta does not directly discuss this. Okay, as you have said, the Vedanta in such matters, it will, I mean, unless it contradicts, it means it accepts Mimamsa. Okay, so unless there is a contradiction, so Vedanta is obviously Uttara Mimamsa. So the Purva Mimamsa, unless it is contradicted, it is treated as accepted. And as far as I know, this Dhatvartha or Akyatartha is not discussed directly in the Vedanta. I tell you as far as I know, because I am not a scholar of Vedanta. So it's only by my general knowledge. I don't think it has been discussed. So if there is a case where Vedanta has to resort to it, they will probably go by the Mimamsakas. I don't know. But again, Vaiyakaranas, they call themselves as Vedantins finally. Vaiyakaranaha Vedanta Tatvanuyayinaha eva. Ataha Vedanta Viruddham Vaiyakaranayrapi nochyate. Tadapyasti. So I don't think in this matter there is a direct clash between Vedanta to either Mimamsa or Vyakarana. That is my general understanding. I should see if there are any specific instances. Anything else?
Okay, we will stop here. Just before we stop, प्रतिवर्गं धात्वर्थप्रकरणस्य कारिकाः एकवारं पठनीयाः. अद्याहं पठामि, शृण्वन्तु. फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते. फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम्. फलव्यापारयोस्तत्र फले तङ् यक् चिणादयः व्यापारे शप् श्नमाद्यास्तु द्योतयन्त्याश्रयान्वयम्. उत्सर्गोऽयं कर्म कर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमम्. व्यापारो भावना सैवोत्पादना सैव च क्रिया कृन्यो कर्म कथापत्तेर्न हि यत्नोऽर्थ इष्यते. किन्तु उत्पादनमेवातः कर्मवत् स्याद्यगाद्यपि कर्म कर्तर्यन्यथा तु न भवेत् तदृशेरिव. निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः. तस्मात् करोतिर्धातोः स्याद् व्याख्यानं नत्वसौ तिङां पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि. किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि. किञ्च क्रियावाचकतां विना धातुत्वमेव न. सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत् पाठमात्रेण युक्तमित्याकरे स्फुटम्. धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्यसंशयस्पष्टः तस्मादस्तु यथाकरम्. अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना अन्यत्राशेषभावात्तु सा तथा न प्रकाशते. फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः. आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः. साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः स घन्यादिनिबन्धनः. सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकार निष्पन्नमसमस्तनञ्. तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम्. यदि पक्षेऽपि वत्यर्थः कारकञ्चनन्यादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना. अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता. कृत्वोऽर्थाः क्त्वा तुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात्. भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं साधुत्वं तदभावेऽपि बोधो नेह निवार्यते. So Vasuji, what you asked? Astyadavapi dharmyamshe bhavye astyeva hi bhavana. Astyadavapi. So sattadishu api bhavana astyeva. Iti granthe eva agre uchyate. Astu. Atra. Yes. Yeah. Are you done with this one here? So, Yes, yes. Karika Pata? Yeah, that's it. Yeah. Kartru karmano kriti. That kriti and this kriti is the same? No. That kriti is krit pratyayas. So it is krit yoge, krit pratyaya yoge kartru karmanoh shashti ityarthah. This kriti is kritihi ikaranta strilinga. That is kriti and that is saptami of krit. Oh, okay. Sorry. Yeah, no problem. Okay. Shri Lakshmi Ramanam Naumi Gauri Ramana Rupinam Sphota Rupam Yatas Sarvam Jagadetad Vivartate. So the next class will be on Thursday, same time, 3:30 p.m. Dhanyavad.